श्रीगणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद्धनुमानकीलकं श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः अथ ध्यानं ध्यायेदाजानुबाहुं धृतशरधनुषम्बपद्मासनस्थम् ीतं वासोऽवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीतामुखकमलमिलल्लोचनं नीरताभं नानालङ्कारदीप्तं ददतमुर्जटामण्डनं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पूसा महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासितूनधनुर्बानं पाणिं नक्तं चरान्तकं स्वलीलया जगत्रातुम् आविर्भूतम् अजं विभुं रामरक्षां पटे प्राज्ञ पापज्ञी सर्वकामदां शिरो मे राघवः पातु भालं दशरथात्मजा कौसल्येयोदृशो पातु विश्वामित्रप्रियश्रुतिघ्राणं पातुमखत्राता मुखं सौमित्रिवत्सला जिह्वा जिह्वाविद्यानि तिप्पातु कण्ठं भरतवन्दिता स्कन्दो दिव्यायुधप्पातु भुजौ भग्नेशकार्मुका करो सीतापतिप्पातु हृदयं जामदग्नजित् मध्यं पातु करध्वंसी नाभिं जाम्बपदाश्रया सुग्रीवेषकटिप्पातु शक्तिनीहनुमत्प्रभु ऊरूरभूतमप्पातु रक्षकुलविनाशकृत् जानुनीसेतुकृत्पातु जङ्घे दशमुखान्तका पादो विभीषण श्रीदः पातु रामोऽखिलं वपु एतां रामबलोपेतां रक्षाम्य पठेत् सच्चिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्चद्मचारिणः न दृष्टमपि शक्तास्ते रक्षितं रामनामभि रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् न रोणलिप्यते पापय भुक्तिं मुक्तिं च विन्द्यति जगज्जैत्रेकमन्त्रेण ना रामनाम्नाभिरक्षितम् यः कण्ठे धारये तस्य करस्था सर्वसिद्धय वज्रपञ्जरणामेदयो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हर तथा लिखितवान् प्राप्त प्रभुदो बुधकौशिका आरामकल्पवृक्षाणां विरामसकलापदाम् अभिरामस्त्रिलोकानां राम, राम, राम श्रीमान्सनप्रभुः तरुणो रूपसम्पन्नौ सुकुमारो महाबलो पुण्डरीकविशालाक्षो चीरकृष्णाजिनाम्बरो फलमूलाशिनो दातो तापसो ब्रह्मचारिणो पुत्रो दशरथस्येतो भ्रातरो रामलक्ष्मणो शरण्यौ सर्वसत्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकृणिहन्तारो त्राये तानो रघुत्तमो आप्तसज्जधनुषा विशस्पृशावक्षया शुगणिशङ्गसङ्गिनो रक्षणाय मम रामलक्ष्मण अग्रतोपतिसदैव गच्छतां सन्नद्धकवची खग्गी चापबाणधरो युवा गच्छन्मनोरथोऽस्माकं रामं पातु सलक्ष्मण रामो दाशरथी लक्ष्मणानुचरो बलि कौसल्ये यौरभूत्तमो वेदान्तवेद्यो यज्ञेश पुराण पुरुषोत्तम प्रमेय पराक्रम प्रमेयपराक्रम इत्येताञ्जपन्नित्यं मद्भक्त श्रद्धयान्वित अश्वमेधाधकं पुण्यं सम्प्राप्नोति संशय रामं दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्येन ते संसारिणो नर रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुस्थं करुणार्णवं गुरुनिधिं विप्रप्रियं धार्मिकं। राजेन्द्रं सत्यसङ्घं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावनारीं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायापतये नमः श्रीराम राम रघुनन्दन राम श्रीराम रामभरताग्रजराम राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गृणामि श्रीरामचन्द्रचरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणं प्रपद्ये माता रामो मत्पिता पितारामचन्द्र स्वामी रामो मत् रामचन्द्र सर्वस्व मे रामचन्द्रो दयालु ज्ञानं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं चितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वा नरयुतमुख्यं श्रीरामदूतं शरणं प्रपद्ये कुजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखा वन्दे वाल्मीकिकोकिलम् आपदापमहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भव बीजानाम् अर्जनं सुखतस्सम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमनिः सदा विजयते रामं रमेशं भजे रामे नाभिहता निशाचर्चमू रामाय तस्मै नमः रामान्नास्ति परायणं परतरं राम्य सदा सोऽस्म्यहं रामे चित्तलय सदा भवतु मे भो बुद्धर राम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रसम्पूर्णं श्रीसीतारामचन्द्रार्पणमस्तु